वरीयाने सते प्रश्नः क्रतो लोकहितं नृप आत्मवित्तसम्मतः पुंसां श्रोतव्यादिषु यः परः श्रोतव्यादीनि राजेन्द्र नृणां सन्ते सहस्रशः अपश्यतामापतत्त्वं गृहेषु गृहमेदिनां निद्रया ह्रियते नक्तं दिवायेन च वावयः दिवाचार्थे हया राजन् कुटुम्बभरणेन वा देहापत्यकलत्रादि स्वात्मसैन्ये स्वस्वपि तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति तस्माद् भारत सर्वात्मा भगवानीश्वरो हरिः श्रोतव्यः कीर्तितव्यस्य स्मर्तव्यस्येक्षता भयम् एतावान् सांख्ययोगाभ्यां स्वधर्म परिनिष्ठया जन्मलाभात् परः पुंसामन्ते नारायण स्मृतिः प्रायेण मुनयो राजन् हृत्वा यदि सेदतः नैगुण्यश्चारमन्ते स्म गुणानुकथने हरेः इदं भागवतं नाम पुराणं ब्रह्मसंहितं अधीतवान् द्वापरादौ पितुर्द्वैपायनादहं परनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेता राजर्षे आख्यानं यदधीतवान्।